यानि भूतानि समागतानि ब्रह्माणि वायानि वरान्तरिक्षे सब्बेव भूता सुमना भवन्तु अतोऽपि सक्कच्च शृण्वन्तु भाषितम् तस्माहि भूतानि सामेत सब्बे मित्तं करोत मानुष्यापजाय दिवाचरन्तो च हरन्ति ये बलिं तस्माहि निरक्षत अपमत्ता यं किञ्चिवित्तं विधवाहुरं वा सखेषु वायं रत्नं पनीतं ननो समन्नति तथागतेन इदम्पि बुद्धे रत्नं पनीतं एतेन सच्चेन सुवद्धि होतु खयं विरागं अमृतं पनीतं यदज्जगासख्यमुनि समाहितो न तेन धम्मेन समद्धि किञ्चि इदम्पि धम्मे रत्नं पनीतं एतेन सच्चेन सुवद्धि होतु यं बुद्धसिद्धो परिवल्लयि शुचिं समाधिमानन्तरिकञ्जमाहो समाधिना तेन समो न विच्यति इदम्पि धम्मे रत्नं पनीतं एतेन सच्चेन सुवद्धि होतु ये पुग्गला अट्ठशतं पसत्ता चत्तारि एतानि युगानि हन्ति ते दक्षिणेया सुगतस्य शावका एतेषु दिनानि महफलानि इदम्पि संघे रत्नं पनीतं एतेन सच्चेन सुवद्धि होतु ये सुप्रयुक्ता मनसा दल्लेन निक्कामिनो गौतमशासनं हि ते पत्तिपत्ता अमतं विगैः लब्धा मुदा निभृतिं भुञ्जमाना इदम्पि संघे रत्नं पनीतं एतेन सच्चेन सुवद्धि होतु यथिन्दखिलो पठविंसितोऽस्या चतुर्भिवातेभिः असम्प्रकम्प्यो तथोपमं सत्पुरुषं वदामि यो अरियसत्यानि अवेच्छ पश्यति इदम्पि संघे रत्नं पनीतं एतेन सच्चेन सुवद्धि होतु ये अरियसत्यानि विभावयन्ति गम्भीरपञ्चेन सुदेशितानि किञ्चापि ते हन्ति भुसपमत्ता न ते भवन् अट्ठमं खादयन्ति इदम्पि संघे रत्नं पनीतं एतेन सच्चेन सुवद्धि होतु सहावस्सदस्सन सम्पदाय तयस्सु धम्मा जहिता भवन्ति सक्काय दिट्ठि विचिकित्सितं च सीलब्धं वापि यदद्धि किञ्चित् चतुर्पाये च विद्वमुद्रो चाभिधानानि अभर्गो खातुम् इदम्पि संघे रत्नं पनीतं एतेन सच्चेन सुवद्धि होतु किञ्चापि शोकं मं करोति पापकं कायेन वाचा बुधचेतसा वा अभवो सोतस्य पटिच्छादाय अभवतादि
यानीद भूतानि समागतानि बुम्मानि वायानि वयन्तरिक्षे तथागतं देव मनुष्य पूजितं बुद्धं नमस्साम सुवद्धि होतु यानीद भूतानि समागतानि बुम्मानि वायानि वयन्तरिक्षे तथागतं देव मनुष्य पूजितं धम्मं नमस्साम सुवद्धि होतु यानीद भूतानि समागतानि बुम्मानि वायानि वयन्तरिक्षे तथागतं देव मनुष्य पूजितं संघं नमस्साम